बहुकालात् प्रभृति जर्मनी देशे संस्कृत प्रचार लग्नः डॉक्टर सदानंद दासः वार्तावली कृते विशदी करोति तत्रत्यां संस्कृत प्रतिष्ठां। नमो नमः। मम नाम सदानंद दासः, अहम् उत्कल्यः अस्मि। अत्र चतुर्दश वर्षेभ्यः लाइप्ज़िग विश्वविद्यालयस्य भारतीय विद्या तथा मध्य एशिय विद्या अध्ययन केंद्रे संस्कृतम् अध्यापयामि। अत्र संस्कृत साहित्यं भारतीय दर्शनं विशेषतः कश्मीर शैव दर्शनं अध्यापयामि। यदि जर्मनी देशस्य संस्कृत विदुषां नामानि वयं वदामः तर्हि सर्वप्रथमं मोक्षमुल्लर भट्ट मैक्स मुल्लर महोदयस्य नाम आगच्छति। मैक्स मुल्लर महोदयः अत्र लाइप्ज़िग विश्वविद्यालयस्य विद्यार्थी आसीत्। गृहं लाइप्ज़िग नगरस्य अनतिदूरे वर्तते। सः अत्र संस्कृतस्य अध्ययनं कृतवान्, ततः परम् इतः बर्लिन् विश्वविद्यालयं गत्वा तत्रापि वैदिकसाहित्यस्य अध्ययनं कृतवान्, ततः परं तस्मात् प्यारिस् विश्वविद्यालयं गत्वा तत्रापि वैदिकसाहित्यस्य अध्ययनं कृत्वा अनन्तरम् आक्स्फोर्ड् विश्वविद्यालये सः प्राचार्यरूपेण कार्यं कृतवान्। तस्य सम्पूर्णं जीवनं सः तत्र आक्स्फोर्ड् विश्वविद्यालये प्राचार्यत्वेन अध्याप्य नीतवान्। संस्कृतभाषा मम मातृभाषा इव भवति, यथा अन्ये सर्वे स्वमातृभाषया सम्भाषन्ते, आङ्ग्लभाषया हिन्दीभाषया, तथा संस्कृतेन अपि अहं सम्भाषितुं शक्नोमि। संस्कृतभाषा एका भाषा अस्ति, यथा अन्ये जनाः अन्याभिः भाषाभिः सम्भाषन्ते तथा संस्कृतभाषया अपि सम्भाषणम् अत्यन्तं सरलं भवति। एकं वाक्यं कः वदति कृत्वा पदेन? ग्रीष्मकालिकसम्भाषणसंस्कृतपाठ्यक्रमम् अहं बहुभ्यः वर्षेभ्यः आरभ्य अध्यापयामि। जलं पिबामि, शोभनं पश्यामि, दृष्ट्वा। आम्, एकं वाक्यं कः वदति? प्रायः प्रतिवर्षं पञ्चदशछात्राः षोडशछात्राः विश्वस्य विविधेभ्यः देशेभ्यः आगत्य एतस्मिन् सम्भाषणपाठ्यक्रमे पठित्वा सम्भाषणसंस्कृतस्य अभ्यासं कुर्वन्ति। This fascination of this language with these longs and shorts and yes, it's like a melody. It's the philosophy and the text that written in Sanskrit got me quite attracted to it. It's about a sensation. It's about the inner feeling. एतस्मिन् वर्षे द्वादश विद्यार्थिनः आसन्, तत्र पेकिङ्ग् विश्वविद्यालयात्, ततः परं लण्डन् विश्वविद्यालयात्, अपि च बुदापेस्ट् विश्वविद्यालयात् विद्यार्थिनः अत्र आसन्। न केवलं भाषायां रुचिः वर्तते, अपि तु भारतीयसंस्कृतौ रुचिः वर्तते, भारतीयदर्शने रुचिः वर्तते, भारतीय इतिहासे रुचिः वर्तते। अत्र वयं न केवलं संस्कृतभाषाम् अध्यापयामः, अपि तु भारतीयदर्शनं, बौद्धदर्शनं, कश्मीरशैवदर्शनं अध्यापयामः। संस्कृतसाहित्ये संस्कृतसाहित्यं, काव्यानि, नाटकानि अध्यापयामः। तत् एवं भवति, प्रतिवर्षम् अहं यदा सम्भाषणसंस्कृतपाठ्यक्रमम् अध्यापयामि, तत्र पाठ्यक्रमस्य अन्तिमदिवसे, समापनसमारोहे, छात्राः एकं लघुनाटकं कुर्वन्ति। तत्र सुभाषितानि अपि गायन्ति, संस्कृतेन गीतं गायन्ति,
तत्र वयम् एकं लघु नाटकं कुर्मः तत् नाटकम् अति लघु भवति एतस्मिन् वर्षे वयम् एकम् आधुनिकं नाटकं कृतवन्तः तस्य नाटकस्य नाम भवति नरकवासः एव वरम् यत् संस्कृतभाषा अतीव वैज्ञानिकी भाषा अस्ति तस्य व्याकरणम् अपि विज्ञानसम्मतं भवति अतः सङ्गणकस्य कृते संस्कृतभाषा अति उत्तमा भाषा अस्ति न केवलं भारते अपि तु अन्येषु देशेषु अमेरिका इत्यादिषु देशेषु अनेके विद्वांसः एतस्य उपरि शोधकार्यं कुर्वन्ति अनुसन्धानं कुर्वन्ति जर्मनीदेश अपि विविधेषु नगरेषु जनाः योगं पठन्ति योगाभ्यासं कुर्वन्ति अतः योगशास्त्रं पठितुमपि संस्कृतभाषायाः आवश्यकता वर्तते अतः संस्कृतं केवलं हिन्दुधर्मस्य विषये सीमितं भवति इति न तस्य क्षेत्रं विशालम् अस्ति संस्कृतभाषा न केवलं धर्मस्य भाषा भवति अपि तु इदानीं तु संस्कृतभाषायाः महत्त्वं वर्धते संस्कृतभाषायां जनानां रुचिः अपि वर्धते जनाः न केवलं धर्मं पठितुं धर्मशास्त्राणि पठितुं संस्कृतं पठन्ति अपि तु सङ्गणकार्थमपि जनाः संस्कृतं पठन्ति संस्कृतं पठित्वा जनाः गणितशास्त्रं पठितुं शक्नुवन्ति अर्थशास्त्रं पठितुं शक्नुवन्ति एकः सहकर्मी लैप्सिक् विश्वविद्यालयस्य अर्थशास्त्रविभागे प्राचार्यः अस्ति सः अपि कतिचित् वर्षेभ्यः आरभ्य इदानीं संस्कृतं पठति संस्कृतभाषायां कौटिल्यस्य अर्थशास्त्रं पठति तद्विषये तस्य छात्रान् अपि पाठयति मिलितवन्तः फ्रम् एट् द टर्न् फ्रम् दि 18th टु द 19th सेञ्चुरि लैप्सिक् वास् एक्चुलि द सेण्टर् आफ् these studies, these Indo-European studies. But also Leipzig was important for Indology itself. The first chair of Indology in Germany was occupied by a brother of Friedrich Schlegel, August Wilhelm Schlegel, that was in Bonn. I think there was another chair in Berlin afterwards, and then there was also a chair in Leipzig at the university we are now. प्रतिदिनम् अहं मम मित्रैः सह संस्कृतेन सम्भाषणं करोमि यदा भारतं दूरवाणीं करोमि तत्र मम मित्राणि सन्ति ये संस्कृतं पठन्ति ये संस्कृतस्य अध्यापकाः सन्ति विश्वविद्यालयेषु तैः सह यदा अहं सम्भाषे तदा संस्कृतभाषया एव सम्भाषे न केवलं भारते अपि तु आस्ट्रेलियादेशे अतः तैः सह यदा अहं सम्भाषे संस्कृतेनैव सम्भाषे